गोदेवताभ्यो नमः नक्षत्रदीपं दर्शयामि। ओम महेन्द्राय नमः पयस्विनी नमः पंचमुखदीपं दर्शयामि। ओम वर्णः गायत्र्या पुषवः मात्रेण त्रीणि पद्मस्य पराधाने ॐ जात नमः गायत्रीभ्यो नमः गायत्रीदीपं दर्शयामि। पूर्णकुम्भदेवं दर्शयामि। ॐ हिरण्यवर्णाभरणे ॐ नीराधनं गृहाणेदं कर्पूरैः कलितं मया कामधेनु समुद्भूते सर्वाभीष्टफलप्रदे इन्द्राण्यातु समायुक्तं वज्रबाणं जगत्प्रभुम् इन्द्रं ध्यादेत्तु देवेशं सर्वमङ्गलसिद्धये। इन्द्राय नमः गोदेवताभ्यो नमः कर्पूरनीराधनं सन्दर्शयामि। ॐ आगावोऽग्मन्मक्रन्नीरन्दकोष्ठेऽनयन्तस्मेदावदेशपुरोवायहस्योन्द्रायचनेन्द्रदेशिकृते ृत्यन्द्रतमवीर्ये यानि कानि च पापानि जन्मान्तरकृतानि ॐ जयन्तजनको देवः सहस्राक्षः पुरन्दरः पुलोमजः पितुर्जिष्णुः तस्मै नित्यं नमो नमः।